ॐ प्रात्थाय प्रतिबोधिता भगवता नारायणे स्वयं व्यासायने भगवीषिणी ओम श्री नमः हरि नम ओम श्री अर्जुन योग विषादराष्ट्र उवाच धर्म क्षेत्रे कुक्षेत्रे समेतायु सवह मामक पाण्डवाश्चैव किमकुर्वत सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवनेकं व्यूढं दुर्योधनस्तद् आचार्यमुपसंगम्य वचनमब्रवीत् पश्यैतां पाण्डुपुत्रेणा आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमत अत्र शूर महेश्वास भीमार्जुनसमायुधि युयुदानो विराटश्च ध्रुपदश्च महारतः दृष्टकेतुश्चेकिताना शाीरादश्च वीर्यवान पुरुज कुंती भोजश्च शैक्ष च नरकुंगव महा युधामन्युश्च विक्रांत उत्तमं जाश्च वीर्यवान सौभद्रो द्रौपदेयाश्च सर्वयेव महाभारतः अस्माकं तु विशिष्टाये तानि बोदत् नायक मम सैन्यस्य सञ्ज्ञार्थं तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयह विकर्णश्च सौमदत्तमैव च अनेच बहुवः शूर मदर्थेते जीवित नानाशासपहरणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितं धन्यवादः